श्रुतिस्मृति पुराणानां आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं अपार करुणा सिंधुं ज्ञानदं शांत रूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। क्रतुस्तिमः कर्मन् कर्मञ्छतमोतिः खजङ्करः अकल्प इन्द्रः प्रतिमानमोजसा थाजना विक्वायन्ते शिशासवाः उत्तेशतान्माघवन्नुच्च भूयास उत्सहस्राद्रिरिचे कृष्णिशुश्रवाः अमात्रन्त्वाधिषणाचित्युषे मह्यधा वृत्राणि जिघ्नसे पुरन्दर त्रिविष्टिधातु प्रतिमा नमोजासस्तिस्रो भूमीरन्द्रपते त्रीणि रोचना अतीदम् विश्वम् भुवानम् ववक्षिथा शत्रुरिन्द्रजनुषासनादासी त्वाम् देवेषु प्रथमम् हावामहे त्वम् बाभूथभृतानासु सा सहिः से मन्नः कारुमुपमन्युमुद्भिदमिन्द्रः कृणोतु प्रसवेऽर्थम् पुरः पञ्जीके धनधनारुरोधितार्भेष्वाजामाघवन्महत्सूच त्वामुग्रमवासे संशीषीमस्यथा न इन्द्रहवानेषु चोदय विश्वाहेन्द्रो अधिभक्तानो अस्त्वपारिष्कृताः सनुयामवाजम् तन्नो मित्रो वरुणो मामहन्तामदीति सिन्धु पृथिवी उदद्यौः। ओम शांति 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 हरि ओम।